ॐ अथ 36 सर्गः। भूयजेव महातेजा हनुमान् मारुतात्मजः अब्रवीत् प्रश्रितं वाक्यं सीता प्रत्ययकारणात्। वानरोऽहं महाभागे दूतो रामस्य धीमतः। रामनामाङ्कितं चेदं पश्य देव्यङ्गुलीयकम्। प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना। समाश्वासिहि भद्रं ते क्षीणदुःखफलाह्यसि। गृहीत्वा प्रेक्षमाणा सा भर्तुः करविभूषणम्। भर्तारमिव सम्प्राप्तं जानकी मुदिताभवत्। चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम्। बभूव हर्षोदग्रं च राहुमुक्ताजिवोडुराट्। ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियं कृत्वा प्रशंस महाकपिं। विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम। येनेदं राक्षसपदं त्वयैकेन प्रदर्शितं। शतयोजनविस्तीर्णः सागरो मकरालयः। विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः। न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभ। यस्य ते नास्ति सन्त्रासो रावणान्नापि सम्भ्रमः। अर्हसे च कपिश्रेष्ठ मया समभिभाषितुं। यद्यसि प्रेषितस्तेन रामेण विदितात्मना। प्रेषयिष्यति दुर्धर्षो रामो न ह्यपरीक्षितम्। पराक्रममविज्ञाय मत्सकाशं विशेषतः। दिष्ट्या सकुशली रामो धर्मात्मा सत्यसङ्करः। लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः। कुशली यदि काकुत्स्थः किं न सागरमेखलां। महीं दहति कोपेन युगान्ताग्निरिवोत्थितः। अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे। ममैव तु न दुःखानामस्ति मन्ये विपर्ययः। कच्चिन्न व्यथितो रामः कच्चिन्न परितप्यते। उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः। कच्चिन्न दीनः सम्भ्रान्तः कार्येषु च न मुह्यति। कच्चित्पुरुषकार्याणि कुरुते नृपतेः सुतः। द्विविधं त्रिविधोपायमुपायमपि सेवते। विजिगीषुः सुहृत् कच्चिन्मित्रेषु च परं तपः। कच्चिन्मित्राणि लभते मित्रैश्चाप्यभिगम्यते। कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः। कच्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः। कच्चित् पुरुषकारं च दैवं च प्रतिपद्यते। कच्चिन्न विगतस्नेहः विवासान्मयि राघवः। कच्चिन्मां व्यसनादस्मान्मोक्षयिष्यति राघवः। सुखानामुचितो नित्यम् असुखानामनुचितः। दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदति। कौसल्यायास्तथा कच्चित् सुमित्रायास्तथैव च। अभीक्ष्णं श्रूयते कच्चित् कुशलं भरतस्य च। मन्निमित्तेन मानार्हः कच्चिच्छोकेन राघवः। कच्चिन्नान्यमना रामः कच्चिन्मां तारयिष्यति। कच्चिदक्षौहिणीं भीमां भरतो भ्रातृवत्सलः। ध्वजिनीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृते। वानराधिपतिः श्रीमान् सुग्रीवः कच्चिदेष्यति। मत्कृते हरिभिर्वीरैर्वृतो दन्तनखायुधैः। कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः। अस्त्रविच्छरजालेन राक्षसान् विधमिष्यति। रौद्रेण कच्चिदस्त्रेण रामेण निगतं रणे। द्रक्ष्यां जल्पेन कालेन रावणं ससुहृज्जनम्। कच्चिन्न तद्धेम समानवर्णं तस्याननं पद्मसमानगन्धि। मया विना शुष्यति शोकदीनं जलक्षये पद्ममिवातपेन। धर्मापदेशात्यजतश्च राज्यं मां चाप्यरण्यं नयतः पदातिं। नासीद्व्यथा यस्य न भीर्न शोकः कच्चित् सधैर्यं हृदये करोति। न चास्य माता न पिता च नान्यः स्नेहाद्विशिष्टोऽस्ति मया समो वा। तावत्त्वहं दूतजिजीविषेयं यावत् प्रवृत्तिं शृणुयां प्रियस्य। इतीव देवी वचनं महार्थं तं वानरेन्द्रं मधुरार्थमुक्त्वा। श्रोतुं पुनस्तस्य वचोभिरामं रामार्थयुक्तं विरराम राम। सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्याञ्जलिमाधाय वाक्यमुत्तरमब्रवीत्। न त्वामिह स्थां जानीते रामः कमललोचनः तेन त्वां नानयत्याशु शचीमिव पुरन्दरः। श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हर्यृक्षगणसङ्कुलाम्। विष्टम्भजित्वा बाणौघैरक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसाम्। तत्र यद्यन्तरा मृत्युर्यदि देवाः सहासुराः स्थास्यन्ति पथि रामस्य सतानपि वधिष्यति। तवादर्शनजेनार्ये शोकेन स परिप्लुतः न शर्म लभते रामः सिंहार्दित इव द्विपः। मलयेन च विन्ध्येन मेरुणा मन्दरेण च दर्दुरेण च ते देवि शपे मूलफलेन च। यथा सुनयनं वल्गुबिम्बोष्ठं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं। क्षिप्रं द्रक्ष्यसि वैदेहि रामं प्रस्रवणे गिरौ शतक्रतुमिवासीनं नाकपृष्ठस्य मूर्धनि। न मांसं राघवो भुङ्क्ते न चापि मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नाति पञ्चमम्। नैव दंशान् न मशकान् न कीटान् न सरीसृपान् राघवोपनयेद्गात्रा त्वद्गतेनान्तरात्मना। नित्यं ध्यानपरो रामो नित्यं शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशं गतः। अनिद्रः सततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते। दृष्ट्वा फलं वा पुष्पं वा यद्वान्यत्सु मनोहरं बहुशो हा प्रियेत्येवं श्वसंस्त्वामभिभाषते। स देवि नित्यं परितप्यमानः त्वामेव सीतेत्यभिभाषमाणः। धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः। सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका। शरन्मुखे साम्बुदशेषचन्द्र निषेव वैदेहसुता बभूव। ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे अङ्गुलीयकप्रदानं नाम 36 सर्गः। ॐ।